उषधीरो मातरः तस्मात् आपो जगदागणः तन्नो देवृष्टापो भवन्ति श्रियो विश्रामनः चन्द्रद्वारान्तरादृशान् नित्यपुष्टान्तरीश्वरीम् ईश्वरीं सर्वभूतानां तायुनोपद्वेषं समर्पयामि। आयानि ते परायणे गृहारोदुष्मिणीः सदाशपुण्डरीकाणि समुद्रशिखरामि पुष्पमालिकां समर्पयामि। नन्दद्वारां दुरादृशां नित्यपुष्टान्तरीशिनीम् ईश्वरीं सर्वभूतानां तायुनोपद्वेषं समर्पयामि। आयानि ते परायणे गृहारोदुष्मिणीः सदाशपुण्डरीकाणि समुद्रशिखरामि पुष्पमालिकां समर्पयामि। ॐ आपोष्टामे पुरस्तानुभोजनानः नयनात्योसमरशवानितेनः कुशतीरो मातरः आपो समर्पयामि। ईश्वरीं सर्वभूतानां समर्पयामि। आयानि ते प्रायणे द्वारोन्दिष्णीः सदा समुद्रशिखरामि पुष्पमालिकां समर्पयामि। ॐ आयानि देवरायणे सुहारोन्दिष्णीः सदाशपुण्डरीकाणि समुद्रशिखरामि पुष्पमालिकां समर्पयामि। ॐ सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायण नमोऽस्तुते। महालक्ष्मी नमः। यन्त्रमध्ये ॐ हां ह्रीं ॐ वाहनमध्ये रक्षिताः ॐ हां ह्रीं ॐ श्रीं ह्रीं महालक्ष्मी नमदानी महालक्ष्मी महाप्राणमर्पयामि। आवाटिकाभ्यो नमः। ॐ ॐ हां ह्रीं ॐ वाहनमध्ये महालक्ष्मी नमः। वाहनमध्ये रक्षिताः काङ्कारज्ञानात्मपरमात्मा सूर्यमण्डलात् हे महालक्ष्मी नमः। वाहनमध्ये आवाहितौ वा संस्थापितो संयुगौ महालक्ष्मी महालक्ष्मी समर्पयामि। आवाहयामि, समर्पयामि। आधारबिन्दुपादिपादं समर्पयामि। अत्यमं समर्पयामि। आपोष्टमय भुव स्थानभोजनात् रामहिरणाक्षोषमोरस्वनितेनः उषधीरो मातरः तस्मात् रगमामयक्षिष्य अजिन्वद आपो जलदागनः तन्नो देवस्य आपो श्रियो दृष्टान्तः दन्तद्वारान्तरादृशान्तपुष्टान्तरीशिनीम् ईश्वरीं सर्वभूतानां कालिमपत्नीं समर्पयामि। आयानि देवरायिणे दुर्वारोहिणीः सदाशपुण्डरीकाणि समुद्रशिखरामि पुष्पमालिकां समर्पयामि। ॐ सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणमूर्ते कुङ्कुमं समर्पयामि। आयामि देवरायिणे दुर्वारोन्दिष्णीः सदाशपुण्डरीकाणि समुद्रशिखरामि पुष्पमालिकां समर्पयामि। ॐ आवाहित महालक्ष्मी नमः। ॐ वाहनमध्ये सुप्रतिष्ठितमस्तु, सुप्रतिष्ठितमस्तु, सुप्रतिष्ठितमस्तु। वाहनमध्ये ॐ आं ह्रीं क्रों चक्रालावासं आपोष्टां व्यवस्थानमुजरात्रमयणाक्योकुमारविश्ववाजितेनः उषधीरुमातरः तस्मात् रगमामुशिष्याज्मद आपो ओ जलराजनः तन्नो ओ देवृष्ट आपो ओं भुवन्विरे श्रियो ओ रविष्टान्तरः शुद्धोदं ह्रीं क्रों चक्रालावासं महालक्ष्मी नमः। वाहनमध्येन्द्रमध्ये स्थिताः ॐ आं ह्रीं क्रों चक्रालावासं सः महालक्ष्मी नमः। वाहनमध्ये ह्यः प्राणाः ॐ आं ह्रीं क्रों चक्रालावासं सः महालक्ष्मी नमः। यन्त्रमध्ये वाहनमध्ये स्थिताः प्रतिमाशुद्धत्वबुद्धिः चाङ्कारज्ञानात्मा परमात्मा सुरमण्डलात् महालक्ष्मी नमः। वाहनमध्ये यन्त्रमध्ये त्रैवादित्यादित्यावायामि। आवाच बुह संस्थापितद्वारान्तरादृशामित्यपुष्टान्तरीषिणीम् ईश्वरीं सर्वभूतानां तायिनोपक्रीशीं गन्धं समर्पयामि। आयाने ते परायणे दुर्वारों दुष्मिनीः सदाशपुण्डरीकाणि समुद्रशिखरामि समर्पयामि। ॐ सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयभ्यस्त्राणो देवी दुर्गे देवी नमोऽस्तुते। आवाहित महालक्ष्मी नमः। गन्धं समर्पयामि, अक्षतं समर्पयामि, पुष्पाणि समर्पयामि। ॐ महालक्ष्मी नमः। ॐ यन्त्रमध्ये वाहनमध्ये सुप्रतिष्ठितमस्तु, सुप्रतिष्ठितमस्तु, सुप्रतिष्ठितमस्तु। పోతే పని కూడా. ಅಣ್ಣೆ. आवाहित महालक्ष्मी नमः। वाहनमध्ये यन्त्रमध्ये ध्यायामि, समर्पयामि, आवाहयामि, समर्पयामि। आधारबिन्दुपादिपादं समर्पयामि। आपोष्टामय भस्तानभोजनादनः अहिर्नाक्यो तथैवादित्यागत ॐ आं ह्रीं क्रों यमराजावासं सः महालक्ष्मी नमः। ॐ यन्त्रमध्ये वाहनमध्ये ईरस्थिताः ॐ आं ह्रीं क्रों यमराजावासं सः महालक्ष्मी मन्त्रमध्ये वाहनमध्ये इह प्राणाः ॐ आं ह्रीं क्रों यमराजावासं सः महालक्ष्मी महायन्त्रमध्ये वाहनमध्ये ईरस्थिताः महालक्ष्मी महा यजमानस्य अस्मिन् वाहनमध्ये यन्त्रमध्ये। गोलंडे। महादेवी च विद्महे विष्णुपत्नी धीमहि तन्नो लक्ष्मी प्रचोदयात्। महादेवी च विद्महे। म्हणलं बरोबर जिंकले। तस्मात् सर्वभूतानां आयुर्वेशं आयानि देवरायणे दुष्मनी हृदात्मकाणि समुद्रशङ्कामि पुष्पमालिकां समर्पयामि। ॐ जनानां प्रसीदत्वं देवी विश्वादिहारिणीं त्रैलोक्यवासिनामिलोकानां प्रोडक्ट बरोबर product. पूजयामि। गन्धद्वारां ईश्वरीं सर्वभूतानां ॐ गन्धद्वारां ईश्वरीं सर्वभूतानां समर्पयामि। आयानि देवरायणे दुष्मनीः समुद्रग्रामे पुष्पमालिकां समर्पयामि। ॐ प्रणदानां प्रसीदत्वं देवी विश्वातिहारिणीं त्रैलोक्यवासिनामिलोकानामृता महालक्ष्मी नमः। यन्त्रमध्ये वादित्यागत्यावयं स्थापयामि, पूजयामि। वन। ॐ ॐ आं ह्रीं इपडि पञ्चनि ॐ आं ह्रीं क्रों यमरालावासं वाहनमध्ये यन्त्रमध्ये स्थिताः प्रतिमाशुद्धस्पर्शबुद्धिस्ताङ्कार ज्ञानात्मा परमात्मा सूर्यमण्डलात् महालक्ष्मी नमः। यन्त्रमध्ये वाहनमध्ये त्रैवागित्यागत्यावयम् आवाच महालक्ष्मी नमः। त्रैवागित्यागत्यावयं स्थापयामि, पूजयामि। महालक्ष्मी नमः। पोष्टामयो भुव स्थानभोजनात् रमहिरणाश्योषु तोमरस्य वाजितेनः उषितीरुमातरः तस्माद्रङ्गमामुक्षस्याजिनोदापो ओ जलदाजनः शन्नो ओ देवरुष्यापो द्विदे संयोरविश्रामनापवित्रो वा सर्वावस्थाङ्गतोभ्यः यस्परेत् पुण्डरीकाक्षभाव्यन्तर्शनि। ॐ गन्धद्वारान्ध्रादृशां पुष्पाङ्गरीशनीम् ईश्वरीं सर्वभूतानां समर्पयामि। पुण्डरीकाणि समुद्रशिखरामि पुष्पमालिकां समर्पयामि। नमस्ते महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदास्ते महालक्ष्मी मोद महालक्ष्मी नमः। वाहनमध्ये ॐ यन्त्रमध्ये अत्रैव आदित्यागत्यावयं स्थापयामि, पूजयामि। ॐ वाहनमध्ये महालक्ष्मी नमः। ॐ ध्यायामि, समर्पयामि समर्पयामि। आधारविन्द्योपाद्यपाद्यं समर्पयामि, अर्घ्यमर्घ्यं समर्पयामि, मुख्यात् समर्पयामि, मधुपर्कं समर्पयामि, पुनरात् समर्पयामि, स्वां समर्पयामि, षोडकस्थानं समर्पयामि। अपोष्टा मयो भुवस्थानपूजादनः महिलाश्योषुकुमरवायुकेनः उषितीरुमातरः तस्मादर्गमाहमिक्षस्याजिमदापो ओ जगदाजनः शन्नो ओ देवरुष्यापो पुण्डरीकाक्षभाव्यन्तर्षि महालक्ष्मी यन्त्रमध्ये वाहनमध्ये शुद्धोदकस्थां समर्पयामि। गन्धद्वारां रादृशां नित्यपुष्टाङ्करीशिनीम् ईश्वरीं सर्वभूतानां तायुक्तेशं समर्पयामि। आयानि देवरायणे गुहालक्ष्मीः सुदासपुण्डरीकाणि समुद्रशिखराणि पुष्पमालिकां समर्पयामि। ॐ स्वस्तिश्रीनाथानां। महाबले घोररूपे महारावे नारदमूर्ते संसारवल्ली शिरोमालाविभूषणे चामुण्डे मुण्डमतने नारायणमूर्ते लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्पे महारात्रि महामाये नारायणमूर्ते मेदे सरस्वती वरे भूति भाभ्रमिदामसि नेते तं प्रसीदेशे नारायणमूर्ते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयभ्यस्रां दुर्गे देवे नमोऽस्तुते। महालक्ष्मी महेन्द्रमध्ये वाहनमध्ये अत्रैवागत्यागत्यावामि स्थापयामि, पूजयामि। इप्पडन्ते। महालक्ष्मी नमः वाहनमध्ये सुप्रदक्षिणः। नाही। आवाय महालक्ष्मी नमः। ध्यायामि, समर्पयामि, आवायामि। टेक्कन, टेक्कन। मध्ये ॐ आं ह्रीं क्रों यमरालावासं सा महालक्ष्मी मन्त्रमध्ये वाहनमध्ये महालक्ष्मी नमः। ॐ यजमानस्य अशोकनामधेयस्य वाहनमध्ये यन्त्रमध्ये अत्रैव आगत्यागत्यावायामि आवाच गृहान् संस्थापितः निरुद्धवन्तु। भृगुऋषि महालक्ष्मी देवताराम प्रधान महारीन्द्रे स्वाहा। जयलक्ष्मी सरस्वती श्रीलक्ष्मी लक्ष्मी राम मम सर्वत महालक्ष्मी नमः। ओम श्रीं ह्रीं क्लीं ऐं महालक्ष्मी कमलां सिंहाय नमः। ओम श्रीं ह्रीं क्लीं ऐं महालक्ष्मी कमलां सिंहाय नमः। ओम श्रीं ह्रीं क्लीं ऐं महालक्ष्मी कमलदारिणी सिंहाय नमः। ओम श्रीं ह्रीं क्लीं ऐं महालक्ष्मी कमलदारिणी सिंहाय नमः। महालक्ष्मी नमः। यन्त्रमध्ये भवानमध्ये ओम महालक्ष्मी मावायामि, महालक्ष्मी मावायामि, महालक्ष्मी मावायामि, महालक्ष्मी आवायामि, स्थापयामि, पूजयामि। महालक्ष्मी नमः। ओम ग्रहा वै प्रतिष्ठा सूक्तं तत्र ग्रहा वै नाना प्रतिष्ठा प्रतिष्ठा सुप्रतिष्ठमस्तु। आपोष्टामयोषितमोदयस्य आपो जगदागनः तन्नो देवस्यापो नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चेतने दिविलीयते। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थितः। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थितः। नमस्तस्यै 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 नमो नमः। महालक्ष्मी नमः। शुद्धोदकं समर्पयामि। गन्धद्भारां नित्यपुष्टां क्रीशिनीम् ईश्वरीं सर्वभूतानां समर्पयामि। आयानि गृहारो दुष्मणीः ಪರವಾಗಿಲ್ಲ. ಸಮರ್ಪಯಾಮಿ। ಸರ್ವಮಂಗಲಮಂಗಲ್ಯೆ ಪರವಾಗಿಲ್ಲ. ಶಿವೇ ಸರ್ವಾರ್ಥಸಾಧಿಕೆ ಶರಣ್ಯೇ ದುರ್ಗೆ ದೇವಿ ನಾರಾಯಣ. ಹಾಂ ನೀ ಪರವಾಗಿಲ್ಲ, ನೀರು ಪರವಾಗಿಲ್ಲ. ಟ್ಯಾಬ್ದ ಆಪರೇಟರ್ ಬೋರ್ಡ್ ಬಂಡು ಬರ್ತಾನೆ. ಶಿವದೂತಿ ಸ್ವರೂಪೇಣ ಹಜದೈತ್ಯ ಮಹಾಬಲೆ ಗೋರೂಪೇ ಮಹಾರಾವೇ ನಾರಾಯಣ ಸಂಸಾಕರಾವದನೆ ಚಾಮುಂಡೇ ಮಂಡಮತರೆ ನಾರಾಯಣ ನಮೋಸ್ತ್ರೆ ಲಕ್ಷ್ಮೀ ಲಜ್ಜೆ ಮಹಾವಿದ್ಯೆ ಶ್ರದ್ಧೆ ಪುಷ್ಪೇ ಮಹಾರಾತ್ರಿ ಮಹಾಮಾಯೆ ನಾರಾಯಣ ನಮೋಸ್ತ್ರೆ ಮೇರೆ ಸರಸ್ವತಿ ವರೆ ಭೂತಿ ಭಾಸ್ಕರ ವಿಧಾಮರೆ ನೇತೆ ತುಂಬ್ರಸೀದೇಶೆ ನಾರಾಯಣ ನಮೋಸ್ತ್ರೆ ಸರ್ವಸ್ವರೂಪೇ ಸರ್ವೇಶೆ ಸರ್ವಶಕ್ತಿ ಸಮನ್ವಿತೆ ಭಯಭ್ಯಸ್ರಾಮದುರ್ಗೆ ದೇವಿ ನಮೋಸ್ತ್ರೆ। ಮಹಾಲಕ್ಷ್ಮೀ ನಮಃ। ಓಂ महालक्ष्मी अनन्तरमध्ये मध्ये वाहनमध्ये तत्रैव आगच्छागच्छामि, स्थापयामि, पूजयामि। ಹಾಂ ಒಳ್ಳೆ ಉಣ್ಣು ತೇರಿ ಅಂದ ಮತ್ತಾರ ಗಂಧ ಯಾ ಮೊಟ್ಟೆ ಆಯ್ತು.